अथ स्पष्टाधिकारः। अदृश्यरूपाः कालस्य मूर्तयो भगणाश्रिताः शीघ्रमन्दोच्चपाताख्या ग्रहाणां गतिहेतवः तद्वातरश्मिभिर्बद्धास्तैः सव्येतरपाणिभिः प्राक्पश्चादपकृष्यन्ते यथासन्नं स्वदिङ्मुखम् प्रवहाख्यो मरुत्तांस्तु सोच्चाभिमुखमीरयेत् पूर्वापरापकृष्टास्ते गतिं यान्ति पृथग्विधाम् ग्रहात् प्राग्भगणार्धस्थः प्राङ्मुखं कर्षति ग्रहम् उच्चसंज्ञोपरार्धस्तद्वत्पश्चान्मुखं ग्रहम् सोच्चापकृष्टा भगणैः प्राङ्मुखं यान्ति तद्ग्रहाः तत्ते शोधनमित्युक्तं फलं पश्चान्मुखे शृणुम् दक्षिणोत्तरतोऽप्येवं पातो राहुः स्वरंहसा विक्षिपत्ते स विक्षेपं चन्द्रादीनामपक्रमात् उत्तराभिमुखं पातो विक्षिपत्यपरार्धगः ग्रहं प्राग्भगणार्धस्थो याम्यायामपकर्षति बुधभार्गवयोः शीघ्रात् तद्वत्पातो यदा स्थितः तच्छीघ्राकर्षणात्तौ तु विक्षिप्येते यथोक्तवत् महत्त्वान्मण्डलस्यार्कः स्वल्पमेवापकृष्यते मण्डलाल्पतया चन्द्रस्ततो बह्वपकृष्यते भौमादयोऽल्पमूर्तित्वाच्छीघ्रमन्दोच्चसंज्ञकैः दैवतैरपकृष्यन्ते सुदूरमतिवेगिताः अतो धनर्णं सुमहत् तेषां गतिवशात् भवेत् आकृष्यमाणास्तैरेवं व्योम्नि यान्त्यनिलाहताः वक्रातिवक्रा विकला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रा ग्रहाणामष्टधा गतिः तत्रातिशीघ्रा शीघ्राख्या मन्दा मन्दतरा समा ऋज्वती पञ्चधा ज्ञेया या वक्रा सातिवक्रगा तत्तद्गतिवशान्नित्यं यथा दृक्तुल्यतां ग्रहाः प्रयान्ति तत्प्रवक्ष्यामि स्फुटीकरणमादरात् राशिलिप्ताष्टमो भागः प्रथमं ज्यार्धमुच्यते तत्तद्विभक्तलब्धो न मिश्रितं तद्द्वितीयकम् आद्येनैवं क्रमात् पिण्डान् भक्त्वा लब्धो न संयुताः खण्डकाः स्युश्चतुर्विंशज्यार्धपिण्डाः क्रमादमी तत्त्वाश्विनोऽङ्काब्धिकृता रूपभूमिधरर्तवः खाङ्काष्टौ पञ्चशून्येषा बाणरूपा गुणेन्दवः शून्यलोचनपञ्चैकाश्छिद्ररूपा मुनिन्दवः वियच्चन्द्रातिधृतयो गुणरन्ध्राम्बराश्विनः मुनिषड्यमनेत्राणि चन्द्राग्निकृतदस्रकाः पञ्चाष्टविषयाक्षीणि कुञ्जराश्विनगाश्विनः रन्ध्रपञ्चाष्टकयमा वस्वर्द्रयङ्कायमास्तथा कृताष्टशून्यज्वलना नगाद्रीशशिवह्नयः षट्पञ्चलोचनगुणाश्चन्द्रनेत्राग्निवह्नयः यमाद्रिवह्निज्वलना रन्ध्रशून्यार्णवाग्नयः रूपाग्निसागरगुणा वस्वग्निकृतवह्नयः
प्रोज्झोत्क्रमेण व्यासार्धादुत्क्रमज्यार्धपिण्डकाः मुनयोरन्ध्रयमला रसषट्का मुनीश्वराः द्वैष्टैकारूपषड्दस्राः सागरार्थहुताशनाः खर्तुवेदानवार्द्र्यर्था दिङ्नगास्त्यर्थकुञ्जराः नगाम्बरवियच्चन्द्रा रूपभूधरशङ्कराः शरार्णवहुताशैका भुजगाङ्क्षे सरेन्दवः नवरूपमहेद्रैका गजैकाङ्कनिशाकराः गुणाश्विरूपनेत्राणि पावकाग्निगुणाश्विनः वस्वर्णवार्थयमलास्तुरङ्गर्तो नगाश्विनः नवाष्टनवनेत्राणि पावकैकयमाग्नयः गजाग्निसागरगुणा उत्क्रमज्यार्धपिण्डकाः परमापक्रमज्यातु सप्तरन्ध्रगुणेन्दवः तद्गुणाज्यात्र जीवाप्ता तच्चापं क्रान्तिरुच्यते ग्रहं संशोध्य मन्दोच्चात् तथा शीघ्राद्विशोध्य च शेषं केन्द्रं पदं तस्मात् भुजज्या कोटिरेव च गताद्भुजज्या विषमे गम्यात् कोटिः पदे भवेत् युग्मे तु गम्यात् बाहुज्या कोटिज्या तु गतात् भवेत्।